ॐ नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् एतावता अस्माभिः संज्ञाप्रकरणं पञ्चसन्धिप्रकरणं तथा सिद्धान्तकौमुद्याः कारकप्रकरणं च अधीतम्। अधुना वयं समासप्रकरणं पठिष्यामः। तत्र पूर्वं समासप्रकरणस्य प्रथमप्रकरणं यद् वर्तते तस्य पारायणं करिष्यामः। ततः अग्रे समास नाम किं, तस्य प्रकाराः के इत्यादिकं सर्वं पश्यामः। भवन्तः प्रतिदिनम् एवं पारायणं कुर्वन्तु। अत्र अष्टाध्यायी.com मध्ये गच्छन्तु। किमपि प्रथमं सूत्रं यद् वर्तते तत्र टैप् कुर्मश्चेत्, यथा समर्थपदविधि अत्र टैप् कुर्मश्चेत् तदागमिष्यति। क्रमेण तस्य पारायणं कर्तुं शक्यते। तत्र प्रथमं प्रकरणम् अव्ययभावप्रकरणम् अस्ति। तस्य पारायणम् एकवारं कुर्मः। अथ समासाः। अव्ययभाव नाम समासप्रकरणमस्ति, क्षम्यताम्, अव्ययभाव इति द्वितीयम्। अथ समासाः। समर्थः पदविधिः। तत्रादौ केवलसमासः। समासः पञ्चधा। तत्र समसनं समासः। स च विशेषसंज्ञाविनिर्मुक्तः केवलसमासः प्रथमः। प्रायेण पूर्वपदार्थप्रधानो व्ययीभावो द्वितीयः। प्रायेणोत्तरपदार्थप्रधानस्तत्पुरुषस्तृतीयः। तत्पुरुषभेदः कर्मधारयः। कर्मधारयभेदो द्विगुः। प्रायेण अन्यपदार्थप्रधानो बहुव्रीहिश्चतुर्थः। प्रायेण उभयपदार्थप्रधानो द्वन्द्वः पञ्चमः। समर्थः पदविधिः। पदसंबंधी यो विधिः स समर्थाश्रितो बोध्यः। प्राक्कडाराः समासः। कडाराः कर्मधारय इत्यतः प्राक् समास इत्यधिक्रियते। सह सुपा सुप्सुपासः वा समस्यते। समासत्वात् प्रातिपदिकत्वेन सुपो लुक् परार्थाभिधानं वृत्तिः। कृत्तद्धितसमासैकशेषसनाद्यन्ता धातुरूपाः पञ्चवृत्तयः। वृत्त्यर्थावबोधकं वाक्यं विग्रहः। स च लौकिकः अलौकिकश्च इति द्विधा। तत्र पूर्वं भूत इति लौकिकः। पूर्व भूतसु इति अलौकिकः। भूतपूर्वः। भूतपूर्वे चरट् इति निर्देशात् पूर्वनिपातः। इवेन समासो विभक्त्यलोपश्च इति वार्तिकं। वागर्थौ इव वागर्था विव इति केवलसमासः। अत्र दोषः वर्तते, वागर्थौ इति भवेत् इति समासाः। एतत् प्रथमम् इंट्रोडक्टरी सेशन् वर्तते, नाम प्रकरणं वर्तते। किं नाम समासः, तत्र समसनं समासः इत्यादिकं सर्वं वयं विस्तरेण पश्यामः एव। समासप्रकरणमस्ति। अद्य किं किं पठिष्यामः तस्य एकवारं परिचयं कारयामि। तत्र समासः नाम किं, तस्य कति प्रभेदाः, तस्य कति प्रकाराः सन्ति, तद् अद्य पठिष्यामः। समासे नाम यत् समस्तपदं भवति, समस्तपदे पूर्वपदं वा उत्तरपदं वा अथवा उभयपदं वा अन्यपदार्थप्रधानं वा नाम कस्य प्राधान्यं भवति तद् ज्ञातव्यं वर्तते, तद् मुख्यं वर्तते। तदपि समासे प्राधान्यं नाम किं, कस्य पदस्य प्राधान्यं, तस्य निर्णयः कथं करिष्यते, तस्य सर्वं चिन्तनम् अद्य वयं करिष्यामः यथाशक्यं। तत्र प्रथमं समासः नाम किम् इति प्रश्नः आसीत्। प्रकरणे एव अस्माभिः पारायणं कृतं। तत्र समसनं समासः। समसनम् इत्यस्य अर्थः भवति अनेकपदानाम् अथवा
पदद्वयस्य एकीभवनं तन्नाम समसनं। समसनं नाम समासः। समसनम् इत्यस्य कृते अपरः शब्दः भवति एकपदीभवनं। कस्य एकपदीभवनं? अनेकपदानां वा द्विपदानां, द्विपदस्य अथवा पदद्वयस्य एकपदीभवनम्। अथवा अपरा व्याख्या कर्तुं शक्यते संक्षेपकरणम् अथवा संक्षिप्तीकरणम् इति समासः। सरलं सरलं वर्तते सर्वम्। अग्रिमम् उदाहरणं यथा दीयते सीतायाः पतिः। अत्र पदद्वयम् अस्ति। पदम् इत्यादिकं भवन्तः सर्वं जानन्ति एव, स्मरन्ति व्याख्यादिकं। सुप्तिङ्गन्तं पदं यस्य अन्ते सुबन्तप्रत्ययाः तथा तिङन्तप्रत्ययाः भवन्ति। किन्तु समासशास्त्रे समासे पद इति शब्देन सुबन्तपदानि स्वीक्रियन्ते। तिङन्तमध्ये समासः क्वचित् भवति, रेयरली इट happens with verbs खादत मोदत, but you will see samas between subanta pada only. Okay, so sitayaha is a sita is the pratipadikam, shashti vibhaktiyanta rupam becomes sitayaha, patihi prathama vibhaktyantam padam। padadvayam asti, padadvayasya ekibhavanam नाम समासः। सीतापतिः इति समासः। तथैव रामश्च लक्ष्मणश्च भरतश्च शत्रुघ्नश्च इति चत्वारि पदानि सन्ति। अनेकपदानाम् एकपदीभवनं यदि कुर्मः चेत् राम लक्ष्मण भरत शत्रुघ्नाः इति एकपदीभवनं भवति। रामश्च तत्र रामः लक्ष्मणः भरतः शत्रुघ्नः इत्यादिकम् आसीत्। अनेकपदानाम् एकत्रीकरणं कुर्मश्चेत् एकपदं भवति राम लक्ष्मण भरत शत्रुघ्नाः इति एकपदं। तदेव कान्सेप्ट् वर्तते, अनेकपदानाम् एकपदीभवनं समासः इति कथ्यते। सीतायाः पति इति अपि उदाहरणम्, अन्यदपि उदाहरणं राम लक्ष्मण भरत इत्यादिकं स्वीकर्तुं शक्यते। समस्यते नाम एकीक्रियते प्रयोक्तृभिः। one who wants to make a samasa, a compound word, they just do sankshiптikaranam, they just put all together and make one pada, that is called samasa. Okay, तस्मिन् समास विषये केचन नियमाः ज्ञातव्याः भवन्ति। के नियमाः? समासः सुबन्तानां भवति न तु तिङन्तानां। नाम किं? शब्दमध्ये समासः भवति, किन्तु कीदृशाः शब्दाः? यत्र सुबन्तप्रत्ययाः भवन्ति। सुबन्त नाम किं? रामः रामौ रामाः इत्यादिकं रूपं साधयितुं सु औजस् अम् औषस् इत्यादिकानि 21 सुबन्तप्रत्ययाः ऐड् क्रियन्ते। To compose a whole or to decline Rama Shabda, we need to add Subanta Pratyaya. And Samasa happens between two Subanta Padas or many Subanta Padas, right? Not between Tiganta Pada. That was a common rule. But later they say, Kvachit, in some places, exceptionally, Subanta Tigantayoho api Kvachit Samasah Bhavati. Kvachit. Nama Katham खादत मोदत। खादत इति अपि तिङन्त अस्ति, मोदत अपि तिङन्त। खादत मोदता इति तत्र समासः। अथवा एहि इति क्रियापदम् अस्ति, यवम् इति सुबन्तपदम् अस्ति, तत्र क्वचित् तत्रापि समासः भवति। तत्तु अवधातव्यः अवधेयविषयः अस्ति। सुबन्तानाम् एव समासः भवति इति नियमः स्मर्तव्यः, तावदेव। एतत्तु अपवादात्मकम् अस्ति, तद् न स्मर्यते तदपि साधु एव। नाम तस्य आधिक्येन उपयोगः नास्ति इति कृत्वा। अस्तु, समासः युगपत् द्वयोः सुबन्तयोः मध्ये भवति। द्वन्द्वे तु युगपत् बहूनां पदानाम् अपि समासः भवति। नाम प्रायः समासः कुत्र भवति? द्वयोः सुबन्तयोः मध्ये, सुबन्तपदयोः मध्ये भवति।
किन्तु द्वन्द्वसमासः तादृशः समासः वर्तते यत्र बहूनां पदानामपि समासः भवति। तद् स्मर्तव्यम्। उदाहरणम् अत्र दीयते। द्वयोः पदयोः समासः कुत्र अस्ति? राज्ञः पुरुषः। राज्ञः इति एकं पदं, पुरुषः इति अपरं पदं। द्वयोः पदयोः समासः क्रियते चेत् समस्तपदं किं भवति? राजपुरुषः। एवमेव नियमः सर्वत्र प्रचलति। किन्तु द्वन्द्वसमासे किं भवति? द्वन्द्वमध्ये बहूनां पदानामपि समासः भवति। द्वयोः मध्ये तु भवति एव, किन्तु बहूनाम् अपि भवति इति विशेषः तत्र। उदाहरणं किं दीयते? हरिश्च, हरश्च, गुरुश्च। समासपदं किं भविष्यति? हरि, हर, गुरवः इति। बहुवचनं यत्र अन्तिमं पदं यद् वर्तते तत्र बहुवचनं कुर्मः, तावदेव। हरिश्च, हरश्च, गुरुश्च, हरिहर गुरवः इति सरलम् अस्ति, बहु क्लिष्टं नास्ति। अस्तु, अग्रे गच्छामः। यत्र कुत्रचित् शङ्का इत्यादिकं भवति पृच्छन्तु। समासकरणवेलायाम् अवधेयः विषयः सः भवति यत्र सुबन्तमध्ये सामर्थ्यम् अस्ति वा न वा तद् द्रष्टव्यं भवति। परस्पर अन्वितयोः सुबन्तयोः समासः भवति यदा पदानाम् अन्वयः भवति। If they are put into natural order, then we can do samasa. For example, Rajnyah Purushah, they are together. Rajnyah Purushah, there is an anvaya. So that's how samasa can happen between Rajnyah Purushah. But if there is no samarthya between two padas, I am going to give one example for that. If there is no samarthya, if there is no akanksha, then samasa will not happen. Okay, regarding this we will be seeing in next slide. Yatra padani uddishya karyam kriyate tat padavidhi, yatra samarthyam asti tatraiva samasah bhavati. Regarding padavidhi, there is one sutra. So again this point I will be elaborating in that sutra. This one. But samarthyam, yatra padanam samarthyam bhavati. Samarthyam nama kim? परस्पर अन्वय योग्यता। यत्र पदेषु योग्यता अस्ति चेत् समासः भवति। तत् सामर्थ्यं द्विविधं भवति। विपेक्षा सामर्थ्यम् एकम् अस्ति वाक्ये, एकार्थी भाव सामर्थ्यं, तत्र मकारः अत्र टाइपो वर्तते, सामर्थ्यम् इति भवेत्, मया सामर्थ्ये इति कृतम् आसीत्, सामर्थ्यम् इति कृतम्। अस्तु, उदाहरणं किं? सामर्थ्यं द्विविधं। प्रथमं सामर्थ्यम् अस्ति व्यपेक्षा सामर्थ्यं वाक्ये इति उक्तं। कथं? वाक्ये पदानां परस्पर अन्वयः भवति चेत् तन्नाम व्यपेक्षा सामर्थ्यं। यदि वाक्यम् अस्ति, वाक्यमध्ये यदि सामर्थ्यम् अस्ति नाम सन्निधि वर्तते पदानां, अन्वयः अपि अस्ति, तदा तत्र किं भवति? समासः भवति। किन्तु सामर्थ्ये यदि नास्ति वाक्ये पदमध्ये, तदा समासः भवितुं नार्हति। उदाहरणं प्रतिपाद्यते। गौः, अश्वः, पुरुषः। अत्र पदानि सन्ति, किन्तु तयोः मध्ये तेषु सामर्थ्यं नास्ति। सामर्थ्य अभावात् अत्र समासः भवितुं नार्हति। द्वितीयमस्ति एकार्थी भाव सामर्थ्यं। यत्र तु द्वे पदे मिलित्वा एकम् अर्थं बोधयतः तन्नाम एकार्थी भाव सामर्थ्यम्। एकम् अर्थं यदि प्रतिपादयति कश्चन शब्द, तद् अस्ति एकार्थी भाव सामर्थ्यम्। तस्य कृते राज्ञः पुरुषः राजपुरुषः इति प्रसिद्धः उदाहरणम् अस्य। किन्तु यदि एकार्थी भाव तत्र सामर्थ्यं नास्ति, तत्र समासः भवितुं नार्हति। उदाहरणं प्रतिपादयामि। भवति, अत्र भवति इति शब्देन सप्तमी विभक्ति स्वीकर्तव्या, सति सप्तमी। भवति सति दर्शनं राज्ञः पुत्रः चोरस्य धावति। अत्र राज्ञः पुत्रः राजपुत्रः इति कर्तुं शक्नुमः वा इति प्रश्नः उद्भवति।
तत्र राज्यपुरुषः इति समस्तपदं न कर्तुं शक्नुमः। कस्मात्? राज्ञः पुत्रस्य अपेक्षा अत्र नास्ति। राज्ञः दर्शनं यदा भवति तदा चोरस्य पुत्रः धावति इति वर्तते। इति कृत्वा राज्ञ तथा पुत्र मध्ये सामर्थ्यं नास्ति। सामर्थ्य अभावात् अत्र समास न भवितुम् अर्हति। राज्ञ इति शब्दः दर्शन इति शब्देन सह अन्वेति। कस्य दर्शनं? राज्ञः दर्शनं। पुत्रः कस्य? चोरस्य पुत्र। इति कृत्वा राज्ञ इति शब्देन सह दर्शनं पदम् अन्वेति, पुत्र इति शब्देन सह चोर इति पदेन सह पुत्र इति पदम् अन्वेति। इति कृत्वा राज्ञः पुत्र द्वयोः मध्ये सामर्थ्य अभावः वर्तते। सामर्थ्य अभावात् तत्र समासः भवितुं नार्हति इति अर्थः। नाम किम्? अवधेयः विषयः एवम् अस्ति, यत्र पदानां सामर्थ्यम् अस्ति, सन्निधि अस्ति, अन्वयः अस्ति, तत्र एव समासः भवितुम् अर्हति। तो यदि कहीं भी वाक्य में ऐसे यदि राज्ञ शब्द तो दिया है, राजपुत्र ऐसा शब्द भी बनता है, समस्त पद बनता है, लेकिन कब बनेगा? जब यहाँ ऐसा वाक्य आएगा राज्ञः पुत्रः गच्छति, ऐसा यदि वाक्य दिख रहा है तो वहां समास कर सकते हो आप। लेकिन यहाँ धावती, इसमें पुत्रः धावती, किसका पुत्र? चोर का पुत्र, तो इसलिए यहाँ समास नहीं हो पाएगा। ऐसा समास हो सकता है चोर पुत्रः धावती, ऐसा हो सकता है। क्यों? इन दोनों में सामर्थ्य है, लेकिन राज्ञः पुत्रः, इन दोनों में सामर्थ्य नहीं होने के कारण यहाँ समास नहीं होगा। समास कहाँ हो सकता है? यहाँ हो सकता है। चोर पुत्रः धावती, ऐसा कर सकते हैं। ठीक है, इतना समझ लीजिएगा। उसमें से ज्यादातर हम फोकस करने वाले हैं एकार्थी भाव सामर्थ्य में। मतलब यदि दो पदों का अन्वय है, उनमें सामर्थ्य है, तो वह समस्त पद हम कर लेंगे। ठीक है। राजदूतः, अत्र तु एकं पदं दृश्यते। अधुना किं ज्ञातव्यः विषयः? एकं पदं, समस्तपदं यदि दृश्यते, समस्तपदे प्राधान्यं पूर्वपदस्य अस्ति वा द्वितीयपदस्य अस्ति, उत्तरपदस्य अस्ति वा द्वयोः पदयोः भवति अथवा अन्यपदस्य एव भवति, तद् ज्ञातव्यम् अस्ति। तत् कथं ज्ञातव्यम् इति प्रश्नः सर्वदा एव भवति। उदाहरणं पश्यन्तु, राजदूतः। अत्र यद्यपि एकं पदं दृश्यते, किन्तु तथापि पूर्वपदम् उत्तरपदं च अत्र अस्ति एव। राज्ञः इति पूर्वपदं भविष्यति, दूतः इति उत्तरपदं भविष्यति। किन्तु तत्र प्राधान्यं कस्य अस्ति? राज्ञ इति शब्दस्य अस्ति अथवा दूत इति शब्दस्य अस्ति इति प्रश्नः खलु। प्राधान्यं कस्य अथवा कः प्रधानः, राजा वा दूत वा? तद् ज्ञातुं किं कर्तव्यं? तत्र किमपि क्रियापदम् आनेतुं स्थापनीयम्, आनीय स्थापनीयम्। उदाहरणमस्ति, राजदूतः गच्छति। यदा वयं गच्छति इति क्रियापदं तत्र योजयामः, गच्छति इति क्रियापदेन किं ज्ञायते? कश्चन गच्छति। किन्तु कः गच्छति? राजा गच्छति उत दूतः गच्छति? तस्य ज्ञानं भविष्यति एव। राजदूतः गच्छति इति पदेन किं ज्ञायते? वदन्तु। राजा का दूत। राजा का दूत मतलब दूत जा रहा है, ऐसा ज्ञान होता है। तो प्राधान्य जानने के लिए क्या करना चाहिए? क्रियापद उसके सामने रख देना चाहिए, राजदूतः गच्छति। अथवा तत्र अपरः अपि पर्यायः वर्तते, विशेषणं योजयामः अथवा प्रश्नः तादृशः कुर्मः। राजदूतः सुन्दरः। कः सुन्दरः? राजा सुन्दरः अथवा दूतः सुन्दरः इति प्रश्नश्चेत् उत्तरं भविष्यति राजदूतः नाम दूतः एव सुन्दरः। अस्तु, तद् एकः प्राधान्यतां ज्ञातुम् अयम् एकः प्रकारः यत् क्रियापदं योजयामः। द्वितीयं विशेषणं योजयामः, सुन्दरः इत्यादिकम्।
समासे यः पदार्थः क्रियया अथवा गुणेन अन्वेति सः प्रधानः इति उक्तम्। क्रियया अन्वेति तस्य उदाहरणमस्ति राजदूतः गच्छति। गच्छति इति क्रिया, तया क्रियया यः पदार्थः पदस्य अर्थः अन्वेति सः प्रधानः भविष्यति। अधुना दूतः इति मुख्यः अर्थः लब्धः। यदा उत्तरपदार्थप्रधानः भवति सः सर्वदा तत्पुरुषः। तस्य विषये आधिक्येन अग्रे पठिष्यामः एव। अधुना उच्यते भिन्नेषु समासेषु भिन्नं भिन्नं प्रधानपदं भवति। नाम समास यदा भवति तदा एकं पदमेव अवशिष्यते, नाम समस्तपदं भवति। तत्र सर्वं मिलित्वा एकम् एव पदं भवति। तत्र पूर्वपदस्य प्रधानता भवति उत उत्तरपदस्य प्रधानता भवति, अयं विचारः सर्वदा आगच्छति एव। तत्र बहवः प्रकाराः तथा सन्ति यत्र कदाचित् पूर्वपदस्य प्रधानता भवति, कदाचित् उत्तरपदस्य प्रधानता भवति, कदाचित् उभयपदस्य प्रधानता भवति, कदाचित् अन्यपदस्य प्रधानता भवति। तद् अनुसारेण समास नामानि स्थाप्यन्ते। तस्य एव अत्र अधुना विषयः ध्यातव्यः अस्ति। समासस्य प्रकारः वस्तुतः प्रकारद्वयम् एव। एकः केवलसमासः, अपरः विशेषसमासः। केवल समासस्य प्रकरणं बहु लघु अस्ति, तस्य कृते विशेषसूत्रं नास्ति, सूत्राणि एव न सन्ति अस्य कृते। विशेषसमासमध्ये प्रकाराः भवन्ति, तदेव अस्माभिः ज्ञातव्यः वर्तते। विशेषसमासः तस्य प्रथमप्रकारः अस्ति अव्ययीभावसमासः। अव्ययीभावः अत्र अव्ययी इति शब्देन एव ज्ञायते, अस्य पूर्वपदं सर्वदा अव्ययं भवति। तत् द्वितीयम् अस्ति तत्पुरुषः। तत्पुरुषस्य प्रथमः भेदः पुनः भवति कर्मधारयः। द्वितीयः प्रकारः भवति द्विगुः। अत्र भेदः, अनयोः भेदः कः इति चेत् प्रथमतया एतदपि अवगच्छन्तु। अव्ययीभावसमासे सर्वदा पूर्वपदस्य प्रधानता भवति। पूर्वपदम् अत्र मुख्यं भवति। यथा दिनं दिनं प्रति, अत्र अव्ययं किम् अस्ति? दिनं दिनं प्रति। अत्र प्रति इति अव्ययम् अस्ति खलु। तत् प्रति इति पदं पूर्वं भविष्यति। प्रत्येकं, प्रतिदिनम्, एकम् एकं प्रति प्रत्येकं, दिनं दिनं प्रति प्रतिदिनं। तो प्रति इति पूर्वपदं तत्र भविष्यति, तस्य एव प्रधानता भविष्यति। अन्यदुदाहरणं यथा शक्ति। नाम किं? शक्तिम् अनतिक्रम्य शक्तेः उल्लङ्घनम् अकृत्वा इति अर्थः। यथा शक्ति, यथा मति इति वदामः खलु। तत्र पूर्वपदं किम् अस्ति? यथा। तस्य प्रधानता वर्तते। नाम किम्? अनतिक्रम्य। यथा इति शब्दस्य कः अर्थः तत्र? अनतिक्रम्य। तद्विस्तरेण पठिष्यामः एव, अत्र केवल उदाहरणार्थं बोधयामि। द्वितीयः समासः अस्ति तत्पुरुषः। तत्पुरुषे कस्य पदस्य प्रधानता भवति? उत्तरपदस्य। नाम द्वितीयं यत् पदम् अस्ति, उत्तरे यत् पदम् अस्ति तस्य प्रधानता भवति। उदाहरणं तत्र वर्तते राज्ञः पुरुषः अथवा राजदूतः अस्माभिः पठितं। तत्र राज इति पदस्य, राज्ञः इति पदस्य प्रधानता नास्ति। प्रधानपदं किं? दूतः गच्छति। राजदूतः गच्छति नाम दूतः एव गच्छति। तत् उत्तरपदार्थप्रधानः तत्पुरुषः इति व्याख्या अग्रे पठिष्यामः। तस्य एव भेदः वर्तते कर्मधारय। कर्मधारय मध्ये किं भवति? विशेषण विशेष्य इति पदं तत्र सर्वदा भवति एव। नीलकमलः इति वदामः खलु। नीलकमलं नाम किं? नीलं कमलं। नीलम् इति विशेषणपदं, कमलम् इति विशेष्यपदं तत्र भवति। तत्र विशेषणविशेष्ययोः मध्ये सर्वदा समासः भवति। तत् कर्मधारय। द्विगुसमासस्य किं विशेषं किम्? अत्र संख्यापूर्वः द्विगुः, त्रिलोकम् इत्यादिकं तत्र भवति।
त्रिलोकं शताब्दी। अत्र समस्तपदस्य पदं यद् वर्तते तत्र किं भविष्यति, संख्या तत्र पूर्वपदे भविष्यति। तेन यदि संख्या दृश्यते तेन ज्ञातुं शक्यते अयं द्विगुसमासः वर्तते, तत्पुरुषस्य भेदः वर्तते इति। तृतीयः प्रकारः अस्ति समासस्य बहुव्रीहिः। बहुव्रीहिः अस्य अर्थः नाम अत्र किं भवति, अत्र किञ्चित् भेदः, अत्र पूर्वपदस्य अपि प्रधानता नास्ति, उत्तरपदस्य अपि प्रधानता नास्ति। अत्र किं भवति, अन्य एव पदस्य प्रधानता भवति। उदाहरणं षडानन दशानन इति कर्तुं शक्यते। अथवा पीताम्बरः, पीतम् अम्बरं यस्य सः पुरुषः कः, स भगवान् विष्णुः अपि भवितुमर्हति, भगवान् श्रीकृष्णः अपि भवितुमर्हति। अत्र पीतम् अपि मुख्यं न, अम्बरम् अपि मुख्यं न। पीतस्य अपि तत्र अर्थः प्रधानता नास्ति, अर्थस्य प्रधानता नास्ति, अम्बरस्य अपि नास्ति। यदा वयं वदामः पीताम्बरम् आनय, नाम यः पीताम्बरधारी पुरुषः अस्ति तम् आनय, केवलं पीतमपि न आनयतु, केवलम् अम्बरमपि न आनयतु। तद्विशिष्टः यः पुरुषः अस्ति तं पुरुषम् आनयतु इति अनेन समासेन स्मार्यते। अन्यपदस्य अर्थस्य प्रधानता अत्र भवति। द्वन्द्वसमासे किं भवति, उभययोः पदयोः प्रधानता भवति। अत्र तु पूर्वपदमपि आवश्यकम्, उत्तरपदम् अपि आवश्यकं भवति। यथा रामश्च कृष्णश्च रामकृष्णौ गच्छतः, रामः अपि गच्छति कृष्णः अपि गच्छति। अत्र रामः गच्छति कृष्णः न गच्छति इति वक्तुं न शक्नुमः। अत्र उभयपदस्य प्रधानता वर्तते। एतत् समरी वर्तते समासस्य। पूर्वपद अव्ययीभाव, उत्तरपद प्रधानः तत्पुरुषः, बहुव्रीहिः अन्यपदार्थ प्रधानः बहुव्रीहिः, उभयपदार्थ प्रधानः द्वन्द्वः। तदेव अत्र समासः वस्तुतः पञ्चधा वर्तते, पञ्चभेदाः मुख्याः। प्रथमः केवलसमासः अस्ति, तस्य विशिष्टं किमपि नामविशेषं नास्ति इति कृत्वा सः तु तावदेव तथैव स्थाप्यते। चत्वारः मुख्यभेदाः सन्ति, अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः। तत्र तत्पुरुषस्य प्रकारद्वयम् अस्माभिः ज्ञातं, कर्मधारयः इति एकः, द्वितीयः अस्ति द्विगुः। अस्तु, पुनः तत्र अव्ययीभावस्य प्रकाराः भविष्यन्ति, सूत्रे एव तत् सर्वं ज्ञास्यते। तत्र त्रयस्त्रिंशत् प्रकाराः सन्ति प्रायः इति उच्यते, किन्तु प्रसिद्धाः 12 एव, तद्वयं पठिष्यामः, 12 पठिष्यामः। तत्पुरुषस्य प्रकाराः पुनः बहवः सन्ति, सामान्यप्रकाराः 7 सन्ति, कर्मधारय इत्यस्य अपि 9 प्रकाराः सन्ति, द्विगु इत्यस्य अपि प्रकारत्रयम् अस्ति, तथा नयप्रभृतयः अपि केचन प्रकाराः तत्र सन्ति। बहुव्रीहिसमासे सामान्य तथा विशेष इति प्रकारद्वयम् अस्ति, तदपि पठिष्यामः। द्वन्द्वमध्ये एतद् मुख्यम्, इतरेतरद्वन्द्वः, समाहारद्वन्द्वः, एकशेषः अपि भवति, तत् पठिष्यामः अग्रे। अतः समासस्य नाम कस्य पदस्य प्रधानता वर्तते तस्मिन् विषये किञ्चित् ज्ञातव्यं। प्रायेण पूर्वपदार्थप्रधानः अव्ययीभावः, नाम यस्मिन् समासे पूर्वपदस्य प्रधानता वर्तते सः समासः अव्ययीभावसमासः। स्मरन्तु एतत् सर्वं महत्त्वपूर्णं भविष्यति। द फर्स्ट constituent is important, that is called पूर्वपद पदार्थ प्रधानः। उदाहरणं दीयते, यथा शक्तिः। अत्र यथा इति अव्ययपदं वर्तते। पुनः यथा इति शब्दस्य अर्थः कः, अनतिक्रम्य, न उल्लङ्घ्य इति अर्थः, अनुल्लङ्घ्य इति भवति खलु। शक्तिमान अतिक्रम्य यथा शक्ति, जैसे मेरी शक्ति अलाउ करते हैं वैसे मैं एक्सप्लेन करूँगा, वैसे हम बोलते हैं ना यथा शक्ति, यथा मति, यथाकृति वगैरह वगैरह। रघुवंशस्य प्रथमे एव सर्गे अस्माभिः
यथा विधि हुताग्नीनाम् इत्यादिकं दृष्टं तत्र अयमेव समासः अव्ययभावसमासः नाम विधिम् अनतिक्रम्य यथा विधि शक्तिम् अनतिक्रम्य यथा शक्ति इत्यादिकं सर्वं ज्ञातव्यं यथा शक्तिः शक्तिम् अनतिक्रम्य प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः उदाहरणम् अस्ति भूतबलिः अत्र भूतबलिः दीयते अत्र भूतः दीयते उत बलिः दीयते बलि इत्यस्य अर्थः नाम मारणम् इत्यादिकं न अत्र बलि इति शब्दस्य अर्थः भवति ओदनस्य अन्नस्य पिण्डः तत् स्वीकुर्वन्तु नाम किमर्थं बलि दीयते भूताय बलिः तत्र किं दीयते यदि दीयते इति क्रियापदम् ऐड् क्रियते चेत् कस्य पदस्य प्रधानता अस्ति किं दीयते भूतं दीयते उत बलिं दीयते बलिः दीयते क्षम्यतां बलि दीयते अन्नस्य पिण्डः दीयते नाम तस्य प्रधानता अस्ति उत्तरपदस्य प्रधानता अस्ति इति कृत्वा अयं तत्पुरुषसमासः अस्ति यत्र उत्तरपदस्य प्रधानता अस्ति सः समासः तत्पुरुषः अन्यदुदाहरणं प्रसिद्ध उदाहरणम् अहं राष्ट्रध्वजं नमामि राष्ट्रं नमामि उत ध्वजं नमामि इति प्रश्नश्चेत् ध्वजं नमामि यत् राष्ट्रस्य स्वरूपम् अस्ति इति कर्तुं शक्यते किन्तु अस्माकं नमस्कारः तु ध्वजं प्रति तत्पुरुषः समानाधिकरणः कर्मधारयः तस्य एव प्रकारः वर्तते कस्य तत्पुरुषस्य तत्र त्रयम् इति न स्थापनीयं वस्तुतः अस्तु यदि भिन्नं भिन्नं स्वीकुर्मश्चर्हि शक्यते तृतीयः प्रकारः इति वक्तुं शक्नुमः तत्पुरुषः एव किन्तु यत्र समानाधिकरणं भवति यत्र समानविभक्ति मध्ये पदानि सन्ति उदाहरणं कथं महान् इति प्रथमाविभक्ति एकवचनमस्ति देवः इति प्रथमाविभक्ति एकवचनं महान् च असौ देवः इति महादेवः महान् च असौ आत्मा इति महात्मा राजश्च असौ देवः इति न राजा च असौ ऋषि इति राजर्षिः देवश्चासौ ऋषिः इति देवर्षिः अयं समासः अस्ति कर्मधारये कर्मधारये मध्ये किं भवति विशेषणं भवति विशेष्यपदं भवति विशेषणं विशेष्यद्वयं पदद्वयमपि समानविभक्तौ भवति तत्र कर्मधारये समासः उत्तरपदं तथा पूर्वपदं हैव सेम नंबर सेम विभक्ति ओके संख्यापूर्वो द्विगुः अत्र किं भवति त्रिभुवनं तत्र पूर्वपदे तत्र किं भवति संख्या भवति यथा त्रयाणां भुवनानां समाहारः त्रिभुवनम् इति उच्यते पूर्वपद इज ऑलवेज हैविंग नंबर ऑलवेज हैव अ नंबर अन्य पदार्थ प्रधानः बहुव्रीः यत्र तु अन्यत् एव पदं प्रधानतया स्वीक्रियते पीताम्बरः नाम किं पीतम् अम्बरं यस्य सः पीताम्बरः उभयपदार्थ प्रधानः द्वन्द्वः रामश्च कृष्णश्च रामकृष्णौ इति here both padas are important and both have individual meaning also रामकृष्णौ गच्छतः यदा वदामः तत्र किं भवति रामश्चासौ कृष्णश्च रामः अपि गच्छति कृष्णः अपि गच्छति इत्यर्थः अधुना लघुसिद्धान्तकौमुदी मध्ये यद् अस्माभिः पारायणं कृतं तत्र प्रत्येकपङ्क्तिशः अध्ययनं वयं करिष्यामः तत्र प्रथमा पङ्क्तिः आसीत् तत्र समसनं समासः इति समसनम् इत्यस्य अर्थः कः कृतः अस्माभिः एकीकरणम् अनेकपदानाम् एकपदी भवनम् अथवा संक्षेपकरणम् इति समासः तदेव अर्थः अत्र वर्तते तत्र समसनम् इत्यस्य अर्थः एकपदी भवनम् अनेकपदानाम् एकपदी भवनं समासः अनेकपदानां संक्षेपकरणं समासः एतावता स्पष्टम् अग्रे समासः पञ्चधा वर्तते कति प्रकाराः समासस्य पञ्च प्रकाराः सन्ति इति अर्थः तत्र आदौ केवलसमासः प्रथमः समासः कः
केवलसमासः। प्रथमसमासः अधिष्यते अस्माभिः केवलसमासः। केवलसमासः इति किमर्थम् उच्यते? स च सः च विशेषसंज्ञा विनिर्मुक्त, तस्य कृते विशेषसंज्ञा न दीयते। किमपि संज्ञा, यथा तत्पुरुषः बहुव्रीहि इति नामानि दीयन्ते, अस्य कृते किमपि नाम न इति कृत्वा केवलसमासः। सः प्रथमः। उदाहरणं किं तस्य कृते? पूर्वं भूतः भूतपूर्वः। अयम प्रसिद्धः, हम जब भाषण वगैरह देते हैं, भूतपूर्व प्राचार्य हमारे कार्यक्रम में उपस्थित है, अथवा भूतपूर्व आमदार मंत्री जो भी कुछ हो, तो हम ऐसा इनका बहुत बार प्रयोग करते हैं। तो भूतपूर्व हमारे विद्यालय के छात्र हो गए, भूतपूर्व मतलब जो पूर्व काल में हो गए। तो ये समास हमेशा केवल समास का जब भी उदाहरण देते हैं तो यही एक उदाहरण वो प्रसिद्ध उसका है, केवल समास का जो देते हैं, बस एक ही मिलता है। और अभी आगे के कुछ समास आपने ऑलरेडी उनकी व्याख्याएं देख ली। प्रायेण पूर्व पदस्य अर्थः सः अर्थः यदि प्रधानः अस्ति चेत् सः अव्ययीभाव समासः। उदाहरणं गंगायाः समीपं, समीपम् इति अत्र अर्थः अस्ति, तत् समीप अर्थ द्योतितुम् उप इति अव्ययपदम् उपयुज्यते। अव्ययीभावे किं भवति? अव्ययीभावसमासे सर्वदा अव्ययपदं भवति पूर्वपदे। चेत् किमपि द्योतयितुं तत्र अव्ययपदं सर्वदा एव पूर्वस्मिन् पदे उपस्थाप्यते, यथा उपगङ्गम्। अधुना तत् कथं भवति तस्य कृते बहु प्रक्रिया तु अस्ति एव, किन्तु अधुना केवलं समासस्वरूपं ज्ञातव्यं तावदेव। तस्य गंगा इत्यस्य गंगम किति कथं भवति तत् अग्रे पठिष्यामः। उपगंगम वसति नाम किं? गंगायाः समीपं वसति इत्यर्थः। प्रायेण उत्तर पदार्थ प्रधानः तत्पुरुषः, राज्ञः पुरुषः गच्छति अथवा राज्ञः पुत्रः गच्छति, समस्तपदं कुर्मश्चेत् राजपुत्रः गच्छति। तत्पुरुषभेदः कर्मधारयः। नीलः मेघः, नीलमेघः वर्षति। अत्रापि किं विशेषपदं, यद्यपि तत्र तत्पुरुषस्य भेदः कथम्? अत्र वर्षति इति क्रियापदेन वयं किं स्वीकुर्मः? कः वर्षति? नीलः वर्षति उत मेघः वर्षति। उत्तरपदस्य प्रधानता अस्ति खलु इति कृत्वा अयमेव तत्पुरुषस्य भेदः। तत्पुरुषः एव, केवलं नाम भिन्न नाम दीयते। कस्मात्? यस्मात् तत्र समान विभक्तिमध्ये एतानि पदानि भवन्ति। नीलः मेघः समानाधिकरणम् अस्ति इति कृत्वा। तथैव कर्मधारय अभूत्। द्विगुः अपि कर्मधारय इत्यस्य भेदः द्विगुः। सप्तः ऋषयः सप्तर्षयः संख्या पूर्वमस्ति। अन्यपदार्थः पीताम्बरः रक्षति। पीताम्बरः रक्षति नाम कः रक्षति? पीतम् अम्बरं यस्य अस्ति सः पुरुषविशेषः रक्षति, विष्णुः रक्षति इत्यर्थः। रामलक्ष्मणौ अत्र तु गच्छतः इति वदामश्चेत् रामः अपि गच्छति, लक्ष्मणः अपि गच्छति।